श्रीमद्वाल्मीकिरामायणं युद्धकाण्डं पञ्चाशीतितमः सर्गः तस्य तद्वचनं श्रुत्वा शोककर्षितः नोपधारयते व्यक्तं यदुक्तं तेन रक्षसा ततो धैर्यमवश् रामः परपुरञ्जयः विभीषणमुपासीनम् कपि सन्निधौ नैरुताधिपते वाक्यं यदुक्तं ते विभीषण भूयस्तो श्रोतुमिच्छामि ब्रूहीयत्ते विवक्षितम् राघवस्य वच

तच्छृणुष्व महाप्रभो त्वत्यकारण सन्तप्ते सन्तप्त हृदया वयं त्यज राजन्निभं शोकं मिथ्या सन्तापमागतं यदियं त्यज्यतां चिन्ता शत्रुहर्षविवर्धिनी उद्यमः क्रियतां वीर हर्षसमुपसेव्यतां प्राप्तव्या यदि ते सीता हन्तव्या शनिषाचराः रघुनन्दन वक्ष्यामि श्रूयतां मे हितं वचः सा द्वयं सा यातु सौमित्रैर्बलेन महता वृतः निकुम्बिलायां सन्प्राप्तं भन्तुं रावणिमाहवे धनुर्मण्डलनिर्मुक् तायर राशि मुक्तायर राशि विश्वेशे विशो पमय ही शरेरहन तुम महेश्वास और आवनिम्समितिंजया ते नवीरे न तपसा वरदानाच्वयंबुआहः अस्त्रम ब्रह्मशीरफः प्राप्तम् कामगाशतुरंगमा सैये शकिला सै सैन्यना प्राप्तकिला यद्युष्टे त्वकृतं कर्म हतान् सर्वां विद्धिनः निकुम्बिलमसंप्राप्तम् अकृताग्निं च यो रिपुः हन्याद्रिन्द्रशत्रो से वधः वरो दत्तो माबाहो सर्वलोकेश्वरेण वै इत्येवं विहितो राजन् वदस्तस्यैष धीमतः वदायेन्द्रजितो राम सन्दिशस्य महाबलम् अते तस्मिन् हतं विद्धि रावणं स विभीषणन विभीषणवच श्रुत्वा रामो वाक्यमाता ब्रवीत् जानामि तस्य रौद्रस्य मायां सत्य पराक्रम सहिव ब्रह्मास्त्र विद्वाविप्राज्ञो महामायो महाबलः करोत्य संज्ञान संग्रामे वेदान सवरुणानपि तस्यान्तरिक्षे चरत सरतस्य महायश महायशः नगतिर्न्यायते गतिर्न्यायते वीर सूर्यस्येव ब्रसं राघवस्तु रिपोर्ज्ञात्वा माया वीर्यं लक्ष्मणं कीर्तिसम्पन्नं इदं वचनमब्रवीत् यद्वा नरेन्द्रस्य बलं तेन सर्वेण संवृतः हनुमत् प्रमुखैशैव यूतपैः सह लक्ष्मण जाम्बवेन क्षप क्षपतिनां सह सैन्येन संवृतः जहितं राक्षससुतं मायाबलसमन्वितम् अयं त्वां सचिवैः सार्धं महात्मा रजनीचरः अभिज्ञात मयाना पृष्ठ गमिष्यति नुम गमिष्य राघव से भीषण जग्राह का मुकश्रेष्ठ मनम पराक्रम अन्नंद कवची खड्गी सशरी वा ुपस्पृश्य हृ हृष्ट्रिब्रवीत् अद्य मत्कार्तु मत्कार, कार्मुकोन्मुक्ताः शरा निर्भिद्य रावणीं लङ्कामभिपति अभिपतिष्यन्ति हंसा पुष्करणीमिव अद्यैव तस्य रौद्रस्य शरीरं मामकाशराः

हरिसैन्येन सर्वे गमभि संवृत वृक्षराजबलं चैव ददर्शपति विष्टितं स गत्वा दूरमध्वानं सौमित्रिर्मित्रनन्दनः राक्षसेन्द्रबलं दूरा तपश्यत् दूयमाश्रितम् ूय ऊहमा आमाश्रितं सम्प्राप्य धनुष्पाणि प्रायायोगमरिन्दमः तस्थो ब्रह्मविधानेन ब्रह्मविधानेन विजेतुं रघुनन्दनः विभीषणेन सहितो राजपुत्रः प्रतापवान् अङ्गदेन च वीरेण तथा निलसुतेन च

अः दिवशता बल विवेशमाणे वाल्मीकि आदि काव्ये युद्ध कांडे पंच तम पंचाशीति सर्गः